अचिन्त्या व्यक्त रूपाय अचिन्त्या व्यक्त रूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् ब्रह्म तस्मै श्री गुरुवे नमः। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम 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 श्री राम जय राम जय जय राम। तदभ्यो नमो नमः। अयि भो मित्राणि, अस्माकं चर्चा सूर्य सिद्धान्तस्य स्पष्टाधिकारे प्रचलति। अयस्मिन् दिने विद्यायाः कोटिज्यायाः साधनं कथं भवेत् इतोपि स्पष्ट परिध्यंशाः स्पष्ट मंद परिध्यंशाः स्पष्ट शीघ्र परिध्यंशाः कथं साध्यन्ते तद्विषये अपि चर्चा अस्माभिः कृता। तर्हि ह्यस्मिन् दिने माधवन महोदयेन या शंका उत्थापिता सा शंका आसीत् मया उक्तम् एकस्मिन् पादे यदि भुजांशाः यथा भवन्ति तान् भुजांशान् यदि त्रिज्यामाने विशोध्यते तदा तदा ये भुजज्यायाः मानं भवति यत्किमपि भुजज्यायाः मानं भवति तम मानं यदि त्रिज्यामाने विशोध्यते तदा कोटिज्यायाः मानं भवति। इतोपि भुजज्यायाः माने यदि कोटिज्यायाः मानं युज्यते तदा त्रिज्यायाः मानं भवति। तद् ह्यस्मिन् दिने मया उक्तम्। तर्हि तत्र शंका उत्थापिता कथं तद्भवति माधवन महोदयेन, तद् विषये अद्य शंकायाः समाधानं कृत्वा अग्रे चलामः। सर्वादौ मानम् उदाहरणं स्वीकुर्मः, येन उदाहरणेन अग्रे गन्तुं शक्नुमः। यस्य आधारेण मानं भवति। अत्र कल्पित उदाहरणं स्वीकुर्मः। तर्हि एकवारं भवत्सु एकम् उदाहरणं वदतु। तर्हि चापमानं वदतु। चापमानं किम्? यस्य उदाहरणं स्वीकुर्मः। माधवन महोदय नागच्छति। सुधीश महोदयः, रिपदमञ्जी स्टॉप नव महोदय किञ्चित् अधुना दृश्यते? आम् समीचीनम्। अत्र सूर्यस्य मन्दोच्चः स्वीकृतः। अत्र ग्रह इत्युक्ते मध्यमसूर्यः अत्र अस्माभिः स्वीकृतः। तदा केन्द्रं सर्वादौ साधनीयं। केन्द्रं किमस्ति? सूर्यस्य मन्दोच्चात् यदि सूर्यस्य मध्यमग्रहः विशोध्यते तदा केन्द्रं प्राप्यते। अत्र सूर्यस्य केन्द्रं प्राप्तम्। सूर्यस्य केन्द्रं प्राप्तम्। अधुना पश्यतु, केन्द्रं शून्य राशितः त्रिराशिपर्यन्तम् अनयोः मध्ये यदि स्यात् केन्द्रं, यदि केन्द्रं
अनयोः मध्ये स्यात् तदा किं भवति? तदा भवति प्रथमपादे। लेस देन 90. यस, एवमेव त्रिराशितः अधिकः षड्राशिं यावत् द्वितीयपादे केन्द्रमस्ति। षड्राशितः नवराशिपर्यन्तं तदा तृतीयपादे नवराशितः द्वादश राशिपर्यन्तं चतुर्थपादे. शून्य राशिपर्यन्तं चतुर्थपादे. चतुर्थे पादे। चतुर्थपादे. पुनः एकवारं पश्यन्तु। सर्वादौ सूर्यस्य मन्दोच्चः स्वीक्रियते। यदि चन्द्रस्य साधनं क्रियते तदा चन्द्रस्य मन्दोच्चः मध्यम चन्द्रः। यस्य ग्रहस्य साधनं करणीयं तस्यैव उच्चः मन्दोच्चः शीघ्रोच्चः वा तस्यैव मध्यमा स्थितिः प्राप्यते। तस्यैव केन्द्रम् आगच्छति। यथा अत्र अस्माभिः सूर्यस्य मन्दोच्चः स्वीकृतः, सूर्यस्य मध्यमा स्थितिः स्वीकृतः, तदा किं भवति? अनयोः अन्तरेण किं प्राप्तं? सूर्यस्य केन्द्रं प्राप्तं। यदा सूर्यस्य केन्द्रं प्राप्तं तदा द्रष्टव्यं केन्द्रस्य स्थितिः प्रथमे पादे वा द्वितीये पादे वा तृतीये पादे, कस्मिन् पादे तस्य स्थितिः स्यात्। अनेन ज्ञायते अत्र केन्द्रम् अष्टराशितः अधिकः अस्ति। तदा एतस्य स्थितिः प्रथमा स्थितिः वर्तते तस्यां न भवति, द्वितीयस्थितौ अपि नास्ति। तृतीयस्थितिः षड्राशितः अधिकं नवराशितः अधिकं यदि केन्द्रं स्यात् तदा केन्द्रं तृतीये पादे। तेन किं ज्ञायते? अत्र केन्द्रं तृतीये पादे अस्ति। अत्र केन्द्रं यतोहि अत्र केन्द्रं किमस्ति? अष्टराशि तृतीयपादे. सप्तंश अष्ट चत्वारिंशत् 240. कला चत्वारिंशत् विकला। एतावत् माने भवति केन्द्रं तृतीये पादे केन्द्रमस्ति। तदा किं कर्तव्यं? तदा अधुना भुजांशाः साध्यन्ते। अत्र भुजांशाः गतांशाः वा? भुजांशाः वा गतांशाः? गतांशाः कथं साध्यन्ते? तदा अत्र नवराशितः न्यूनम् अस्ति, षड्राशितः अधिकम्, अतः षड्राशि विशोध्यन्ते। इति मानमस्ति केन्द्रम्। तदा एतस्मिन् माने षड्राशि विशोध्यन्ते। तदा 40 कला विकला 48 कला सप्तंशाः द्विराशि राशिद्वयम् तृतीयपादे अस्ति। एतद् किमस्ति? तृतीयपादे गतांशाः। एतद् मानं किमस्ति? गतांशाः
भुजांशाः वा। यतो हि प्रथमे तृतीये पादे च, प्रथमे तृतीये पादे किमस्ति? यतो हि प्रथमे तृतीये पादे वा, प्रथमे तृतीये पादे वा गतांशाः भुजांशाः भवन्ति, गम्यांशाः कोटिः। अनेन किं ज्ञायते? अनेन ज्ञायते यत् अत्र केन्द्रं यदस्ति तस्मात् केन्द्रात् षड्राशि विशोधन्ते। यदि केन्द्रस्थाने यदि राशि पंचराशयः अंशकला विकलासहितः पंचराशयः भवन्ति तदा ततः राशित्रयं विशोध्यते। तथा यतो हि अनयोः मध्ये अत्र षड्राशितः अधिकः नवराशितः न्यूनम्, अतः यद् मानम् अस्ति तद् मानं मानात् षड्राशि विशोध्यन्ते, एतद् मानं नवराशितः विशोध्यन्ते, तदा गम्यांशाः। अत्र गतांशाः प्राप्ताः, एवमेव गम्यांशाः अपि प्राप्यन्ते। पश्यन्तु गम्यांशाः। सूर्यस्य मंद केंद्रम अतः पश्यन्तु गम्यांशाः कोट्यंशाः वा कथम अत्र सूर्यस्य मंद केंद्रम यद् वर्तते ततः तस्य विशोधनं नवराशितः क्रियते। यतो हि नवराशितः न्यूनं षड्राशितः अधिकम्। षड्राशितः अधिकम् अनेनैव कारणेन किं भवति? एतस्मात् केन्द्रात् षड्राशि विशोध्यन्ते, तदा भुजांशाः प्राप्यन्ते। यदा भुजांशाः भवन्ति, भुजांशानां ज्या भुजज्या, कोट्यंशानां ज्या कोटिज्या। कोटिज अधुना भुजांशाः कोट्यंशाः ये भवन्ति तेषां साधनम् अत्र अस्माभिः क्रियन्ते। कथम्? अत्र पश्यन्तु भुजांशान्
भुजकला क्रियते। अत्र वस्तुतः भुजांशाः न भवन्ति, भुजराशयः भवन्ति, भुजराश्यादि भवन्ति, यतोहि राशि अपि भवति। अत्र राशिद्वयमस्ति, राशिस्थाने द्वयम्, एकस्मिन् राशौ 30 अंशाः, अतः 30 संगुण्य 7 संयोज्यते। यद् मानमत्र प्राप्यते तस्मिन् माने षष्ठीभिः संगुण्य 48 युज्यते। अत्र पश्यन्तु, मित्राणि, अत्र भुजांशान्, वस्तुतः भुजांशाः न भवन्ति, अत्र राशि अपि अस्ति। भुजराश्यादि माने कलात्मकं क्रियते। भुज राश्यादि, राश्यादीन्, भुजराश्यादीन् भुजकला क्रियन्ते। राशिस्थाने 30 संगुण्य अंशाः युज्यन्ते, यतोहि एकस्मिन् राशौ 30 अंशाः, 30 संगुण्य अंशाः संयुज्य तदा अत्र सप्तषष्ठी भवति। एतस्मिन् संख्यायां षष्ठीभिः संगुण्यते, यतोहि कलामानं क्रियते। तदा कलामानं कृत्वा अग्रे कलामानं यदस्ति ततः योजनम्। एतद् भवति भुजकलामानं। एतद् भवति भुजकलामानम्। अधुना किं साध्यते? अधुना कोटिकला साध्यते। कोटि राश्यादीन् कोटिकला क्रियन्ते। अत्र राशिस्थाने शून्यं गुणा 30 धन 22 षष्ठी भी संगुण्य कलादिमानं युज्यते। अत्र 30 भी संगुण्य शून्यं भवति। शून्यमाने 22 योजनेन 22 अंशेषु षष्ठी भी संगुण्य 11 कला 20 विकला योज्यन्ते। अत्रैव एतस्य वेरिफिकेशन् क्रियते। अत्र पश्यन्तु, अत्र भुजांशाः ये भवन्ति तान् भुजांशा वस्तुतः अत्र भुजराश्यादिमानम् अस्ति। राशि यास्यादिमाने भुजकलादिमानं क्रियन्ते।
तदा राशिस्थाने यः अंकः तस्मिन् अंके 32 संगुण्ये अंशान् संयोज्य यदमानं भवति तद् अंशात्मकं मानम्, अंशात्मके माने कलादिमानं युज्यन्ते। तदा किं भवति? अत्र भवति भुजकलादिमानम्। एवमेव यदमानं नवराशितः सूर्यस्य केन्द्रं विशोधनेन यदमानम् अत्र अस्माभिः प्राप्तं तद् कोट्यंशाः। कोट्यंशान् वा कोटिराश्यादीन् कोटिकला क्रियन्ते। तदा किं सूत्रं? कोटिकला माने शून्य 320 संगुण्ये 22 संयोज्यते। अत्र राशिस्थाने शून्यं, शून्य संख्यायां कस्यापि गुणनं क्रियते चेत् तदा शून्यमेव भवति। अतः शून्यं भवति अन्योः योग गुणनं। शून्ये 22 संयोज्य 22 अंशाः, 22 अंशे षष्टिकलाभिः संगुण्य कला संयोजनेन भवति कलादिमानम्। एतद् मानं भवति कोटिकलामानम्। कोटिकलामानम्। अत्र पश्यन्तु, भुजांशाः कोट्यंशाः ये भवन्ति, भुजकला कोटिकला ये भवन्ति। भुजकला धन कोटिकला, एतद् मानं नवराशि तुल्य भवेत्, त्रिराशि तुल्य भवेत्, त्रिराशि तुल्य। यतो हि एकस्मिन् पादे त्रिंशतंशाः, त्रिंशतंशेषु एतावत् कलामानं भवति। अतः पश्यन्तु, पश्यामः, एतदस्ति नव 40 68 40 धन चत्वारिंशत् विंशतिः भवति शून्यमेव। एक अग्रे 4 8 1 कैरी 0 6 3 1 कैरी 0 0 3 1 कैरी 4 4 1 5। अस्तु, पश्यन्तु, एतदेव मानं भवति त्रिराशिमानम्। अत्र ध्यानेन द्रष्टव्यम्, यतो हि एकस्य एव उदाहरणस्य भुजांशाः वा भुजकला कोटिकला अत्र अस्माभिः प्राप्ता। अधुना एतस्य ज्या प्राप्यते, यतो हि वस्तुतः एतस्य तादृशी आवश्यकता अस्ति न वा तद् न ज्ञायते, परन्तु शंका उत्थापिता, अंशेन यदि शंका उत्थापिता तस्य समाधानं भवेत् इति मम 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 उपरि दायित्वम्। अतः इतः क्रमशः अग्रे चलामः, यतो हि गणित प्रक्रिया एतस्य उदाहरणस्य केवल कल्पित उदाहरणं मया स्वीकृतम्। अत्र एतद् उदाहरणं कल्पितम् अस्ति। अत्र किं किं कल्पितम् अस्ति? मध्यम सूर्यः अत्र मया कल्पितः, परन्तु मध्यम सूर्य कल्पना द्वारा न आगच्छति। मध्यम सूर्य तु अहर्गण अनुपातेन एव भवति। एवमेव मध्यम सूर्यः मन्दोच्चः अत्र मया स्वीकृतः। मन्दोच्चः अपि गणित प्रक्रिया द्वारा मन्दोच्चः अस्माभिः प्राप्तः, न तु केवल कल्पनीय एव। परन्तु अत्र गणना कथं भवेत् तस्य कृते मया सूर्य यस्मिन् राष्ट्रंश कला विकलायां सूर्यस्य मन्दोच्चः अस्ति तद् तु स्वीकृतं, परन्तु मध्यम ग्रह कल्पनया, यतो हि एतस्य ज्ञानं भवेत्, तद्धिया मया अत्र मध्यम सूर्यः कल्पितः।
वस्तुतः मध्यम सूर्य अहर्गण अनुपातेन यद आगतम तस्यैव साधनं कर्तव्यम्। तदा किं भवति? सर्वादौ मंदोच्चात मध्यम ग्रह विशोधनेन भवति मंद केंद्रम। सूर्यस्य अत्र केंद्रम अस्ति, एतद् केंद्रम भवति मंद केंद्रम। सूर्यस्य मंद केंद्रम अस्ति, यतो हि सूर्यस्य शीघ्र केंद्रम अस्ति एव न, अतः सूर्यस्य मंद केंद्रम आगतम। यदि मंद केंद्रम वा केंद्रम, यदि केंद्रम शून्य राशितः त्रिराशिभ्यन्तरे यदि केंद्रम स्यात् तदा प्रथमे पादे, त्रिराशितः षड्राशिं यावत् द्वितीय पादे, षड्राशितः नवराशिं यावत् तृतीय पादे, नवराशितः द्वादश राशिं यावत् चतुर्थे पादे केंद्रस्य स्थितिः स्यात्। यदि केंद्रस्य स्थितिः तथा अस्ति तदा किं भवति? केंद्रम तृतीय पादे अस्ति इति उद्घोषः। यतो हि केंद्रम षड्राशितः अधिकं नवराशितः न्यूनं स्यात् अत्र, तदा अस्माभिः प्राप्यते यत् केंद्रम तृतीय पादे। तदा अधुना भुजकला कोटिकला ज्ञानम अधुना क्रियते। यतो हि भुजकला कोटिकला मानेनैव भुजज्यायाः कलात्मक मानम् अस्माभिः प्राप्यते। तस्य कृते अत्र किम् अपेक्षितम्? अत्र अस्माभिः ज्ञायते यत् केंद्रम यद् भवति तस्मात् केंद्रात् पादस्य आरंभ बिंदु यः अस्ति तस्य विशोधनम्। तृतीय पादस्य आरंभ बिंदु भवति षड्राशि, अतः षड्राशि यत्र लिखितः तदा यद् अन्तं भवति तद् अन्तं भवति गतांशाः भुजांशाः वा। एवमेव गम्यांशाः अपि साध्यन्ते। गम्यांशाः नाम ये पादे ये भोक्तुं योग्याः भवन्ति, ये व्यतीताः पादे ते तु गतांशाः भुजांशाः वा, ये भोक्तुं योग्याः ते गम्यांशाः भवन्ति। तृतीय पादे वयं जानीमः, तृतीय पादे गम्यांशाः कोट्यंशाः भवन्ति, गतांशाः भुजांशाः भवन्ति। अनेनैव कोट्यंशाः किं स्यात्? सूर्यस्य केंद्रं यद् भवति, मंद केंद्रं यद् भवति, तस्य विशोधनं क्रियते तृतीय पादस्य अधिकतम मानेन। तृतीय पादस्य समाप्तिर्भवति नवराशौ, नवराशितः मंद केंद्रं विशोध्यते। तदा यदमानम् अस्ति तदमानं भवति गम्यांश कोट्यंशाः वा, गम्यांशाः कोट्यंशाः वा। अत्र भुजांशाः प्राप्ता, अत्र कोट्यंशाः प्राप्ता। तदा एतान् भुजांशान् वा भुजराशीन् राश्यादीन् भुजकला क्रियन्ते। अत्र कोट्यंशाः ये भवन्ति तान् कोट्यांशान् वा कोटिराश्यादीन् कोटिकला क्रियन्ते। यदा भुजकला भवन्ति कोटिकला भवन्ति, अनयोः योगः अवश्यमेव कर्तव्यम्। तेन किं भवति? तेन क्रॉस वेरिफिकेशन भवति। यथा गणितम् अस्माभिः कृतं तद् सत्यमस्ति न वा, तस्य सत्यतायाः परीक्षणम् अनेन अस्माभिः क्रियन्ते। एतावत् पर्यन्तं गणना भुजकला भुज कोटिकलायाः भवति। इतः अग्रे भुजकलायाः माने भुजज्याया का, कोटिकला माने कोटिज्या का, तद विषय चलामः। रिपुदमन जी स्टॉप ऑन। अत्र भुजकला मया स्वीकृतः। भुजकला मानं यद् अस्माभिः गणित द्वारा प्राप्तं तस्य उदाहरणं स्वीकुर्मः। भुज कोटिकला मानं यद् प्राप्तं तस्य उदाहरणं स्वीकुर्मः। अस्मिन् माने किं कर्तव्यं? तदा 4068 कला 40 विकला एतस्मिन् माने 25+200 इत्यनेन विभज्यते। यतो हि ज्यापिंड साधन प्रसंगे सूत्रम् आसीत् राशि लिप्ताष्टमो भागः प्रथमं ज्यार्धमुच्यते।
तत्तद्विभक्तलब्धो न मिश्रितं तद्वितीयकम् आद्येनैवं क्रमात् पिण्डान् भक्त्वा लब्धो न संयुतम्। एतस्य कलात्मक मानस्य समीपे किम् अस्ति अत्र पश्यन्तु। 225 तदा एकवारं गतं 225 1 8 2 8 पे देखिए 26 200 18 8 40 अत्र पश्यन्तु 18 चापाः व्यतीताः। यतो हि 25 अधिक 200 इति प्रत्येक चापस्य उत्तरोत्तरवृद्धि एतावदेव अस्ति। अतः 25 200 इत्यनेन विभज्यते तदा यदमानं भवति तन्मानं भवति 18 गतचापमानम्। अतः गतचापाः व्यतीताः कति 18 चापाः। 18तमी चापस्य यदमानं वर्तते चापस्य मानं किम् अस्ति 18तमी तदा शेषं किं प्राप्तम् 18 कला। तदा 18तमी चापस्य ज्यामानं किम् अस्ति 18तमी चापस्य मानम् अस्ति 3177 कलात्मक। अत्र पश्यन्तु एतावत् मानम् अत्र अस्माभिः प्राप्तम् 18तमी चापस्य जा। तदा 19तमी चापस्य जा का सात जा भवति 3256। 18तमी अत्र विशोध्यते। एतस्य संज्ञा भवति गतगम्यान्तरम्। एतस्य संज्ञा भवति गतगम्यान्तरम्। गतगम्यान्तरम् इत्यस्य गुणः किं क्रियते गतगम्यान्तरम् गुणा शेषं भागः। यतो हि अत्र त्रैराशिक कः 25 इत्यस्मिन् चापात्मके माने गतगम्यान्तरं प्राप्तम्। तो हि अनयोः मध्ये चापस्य अन्तरं किम् एतस्मिन् चापात्मके माने गतगम्यान्तरं। गतगम्यान्तरे शेषस्य गुणनं शेष भवति यत्र 18 कला। गतगम्यान्तं भवति 79। तदा अत्र गणितद्वारा किं प्राप्तं पश्यन्तु। अत्र मित्राणि पश्यन्तु 79 मल्टिप्लाई 18 डिवाइडेड बाय 225 6.32।
अत्र 6 सर्वादौ 6 भवति। अत्र पश्यामः गुणा किमस्ति, एतस्य गुणनफलं भवति 1422 डिवाइडेड बाय 225। 1422225 इत्यस्य गुणा क्रियते चेत् षड् अत्र आगतम्। $72. 72 multiply 60 $60. 4320. 4320. पुनः एतस्य भागः दीयते। अत्र पश्यन्तु, एतावत् मानम् अत्र कला विकलात्मक मानम् अत्र प्राप्तम्। एतस्य कलादिमानम् अत्र प्राप्तं षड्कला ऊनविंशति विकला। एतस्य योगः 18तमी चापमाने क्रियते। 18तमी चापमानं यदस्ति तस्मिन् माने एतस्य योगः क्रियते। चापस्य ज्या किमासीत् 3177 कला। अत्र किं युज्यते, षट्कला 19 विकला। एतावत् मानं भवति ज्यानां भुजज्या। यतोहि अत्र भुजकला अस्माभिः स्वीकृतः, भुजकलायां भुजज्या अत्र अस्माभिः प्राप्ता। अत्र भुजज्यायाः मानं कथं क्रियते, तस्य उदाहरणम् अत्र उपस्थाप्यते। सर्वादौ भुजकलामाने 25+200 इत्यस्य भागः दीयते। या लब्धिः सर्वादौ आगच्छति, या लब्धिः अस्माभिः प्राप्यते, सा लब्धिः भवति गतचापात्मकम्। यदा गतचापात्मकं या लब्धिः भवति ततः तस्य मानं ज्यामानं तत्र स्वीक्रियते। ततः अग्रिम चापः यः भवति तस्य मानमपि स्वीक्रियते। अत्र गतचापः भवति 18, गम्यचापः भवति 19। अतः 19 चापस्य ज्यामानात् 18तमी चापस्य ज्यामानं यद्वर्तते ततः विशोधनम् अत्र भवति। तेन गतगम्यान्तरं प्राप्तम्। या तदा गतगम्यान्तं यद् भवति तस्मिन् गतगम्यान्तरमाने शेषं यद् लब्धं, शेषं किम् अत्र लब्धं, शेषं लब्धम् 18। अतः 18 संख्यायाः गुणनम् अत्र अस्माभिः कृतं। 25+200 इत्यस्य विभागः। तदा तेन किं प्राप्तं, षड्कला 19 विकला। अत्र शेषं पश्यन्तु, 25+200 इत्यस्य अर्धं भवति प्रायः 12.5 अधिक 100। ततः न्यूनं मानमस्ति, अतः एतस्य एतत् त्याज्यम्।
यदि अर्धं वा अर्धाधिकं शेषमस्ति तदा तस्य स्थाने अत्र एकोनविंशति स्थाने 20 कर्तव्यम्। एतस्य योगः क्रियते 18तमी चापस्य ज्यामाने। तदा किं प्राप्तं? तदा यद् प्राप्तं तद् भवति भुजकलामानम्। अत्र भुजकलामानं साइन इत्यस्य मानम् अत्र प्राप्तम्। अधुना कोटिकलायाः मानमपि अनेनैव प्रकारेण क्रियते। गतचाप। अत्र षष्टितमी उत्कर्मज्या उत्कर्मज्यामानं। यतो हि प्रथम कर्मज्या अत्र भुजज्या अत्र कर्मज्या भवति, उत्कर्मज्या कोटिज्या भवति। परंतु द्वितीय चतुर्थे पादे इतः विपरीत स्थिति, इसका अपोजिट होगा। यदि संपाद में करते तो यहाँ पर 18वीं उत्कर्मज्या लेते, परंतु अत्र किम षष्ठी पंचमी षष्ठी अत्र उत्कर्मज्या अत्र स्वीक्रियन्ते। ये बात है। तद्मानं किम वर्तते? 261 कला 182 कला। श्लोक संख्या 15तः आरभ्य 27 पर्यन्तं कर्मज्यायाः उत्कर्मज्यायाः मानानि मया उपस्थापितानि सूर्य सिद्धान्ते यानि मानानि भवन्ति। अत्र अनयोः अन्तरं क्रियते। एतस्य नाम भवति गतगम्यान्तरम्। अत्र 9 5 5तः 15तः 8 विशोध्यते। तदा एतावत् मानमस्ति गतगम्यान्तरम्। अत्र पुनः सूत्रं स्थाप्यते। गतगम्यान्तरम् मल्टीप्लाई शेषम (79 × 206) तदा संख्या भवति 16274 इत्यस्मिन् 225 इत्यस्य भागा दीयते।
एतस्य अर्धं यद् वर्तते ततः अधिकम् अत्र वर्तते। अयि भवतानि पश्यन्तु। अयि भवतानि पश्यन्तु अत्र षष्टि चापस्य मानं यद् वर्तते, षष्टि चापस्य मानं यद् वर्तते ततः अत्र उत्थापनम् अत्र अस्माभिः कृतम्। एतस्मिन् माने अत्र षष्टितमी उत्कर्मज्यायामानात् सप्तमी उत्कर्मज्यायाः मानम् अत्र विशोधितम्। अनयोः अन्तरं भवति नव नवसप्तति। एतस्मिन् माने शेषस्य गुणनं क्रियते। शेषस्य गुणनं कृत्वा या लब्धि अस्माभिः प्राप्ता सा लब्धि भवति द्विसप्तति। अत्र शेषत्वेन यद् भवति तस्मिन् शेषे षष्ठिभिः संगुण्यते, तदा यद् मानं भवति तद् मानं भवति 19। अत्र 19 अत्र अस्ति 19। एकवारं गतम्। सन्देहं पृच्छामि। हरि ओम्। अत्र एकस्य योगः, अत्र 20 विकला भवति। अष्टादश अत्र पंचतमी उत्कर्मज्यामानं 182 कला। एतस्मिन् माने एतस्य योगः क्रियते। एतद् मानं वर्तते, एतद् मानं वर्तते अत्र एतस्य ज्ञानम् अत्र अस्माभिः प्राप्तम्। अत्र पश्यन्तु पुनः एकवारम्। उत्कर्मज्या माने षष्ठी उत्कर्मज्या कथं ज्ञायते? षष्ठी उत्कर्मज्या यतोहि गम्ये उत्कर्मज्या भवति षष्ठी, पंचमी उत्कर्मज्या भवति एतावत् भवति। अनयोः अन्तरम् एतावत् गतगम्यान्तरं यद् भवति तस्मिन् गतगम्यान्तरे शेषस्य गुणनं कृत्वा 25+200 इत्यस्य भागः दीयते, तदा 270 लब्धिरूपेण आगच्छति। तदा 270 अत्र शेषं यद् भवति तस्मिन् शेषे षष्टिभिः संगुण्य यद् मानं भवति तस्मिन् माने एतस्य गुणा क्रियते, तदा विभागः पुनः तदा पंचमी चापस्य उत्कर्मज्यामानं यद् भवति तस्मिन् माने एतस्य शेषस्य गुणनं क्रियते, तदा एतावत् मानं भवति। एतावत् मानं किमस्ति? कोटिकलामानम्। अधुना किं क्रियते? अनयोः योगः क्रियते। भुजज्यामानं 3183 कला 19 विकला। कोटिकला कोटिज्यामानं
अत्र पश्यन्तु मित्राणि, अत्र त्रिज्यायाः मानं किमस्ति? 3438 कला। एतस्य मानम् अत्र पश्यन्तु 34, अत्र 30 अधिकम् अस्ति, अतः 3438। अत्र किञ्चित् न्यूनं किमर्थम् आगच्छति? यतोहि अत्र 40 गुणा इत्यस्य गणितम् अत्र अस्माभिः न कृतम्। अत्रापि 20 यद् भवति तस्य गणितमपि अत्र अस्माभिः न कृतम्। अनेनैव अत्र 21 विकलायाः अन्तरम् आगतम्, अन्यथा तस्य अनयोः साम्यं भवत्येव। अनेनैव प्रकारेण उत्कर्मज्यायाः कर्मज्यायाः अनयोः गणना भवति। भुजकलामानेन कथं भुजज्यायाः मानं, कोटिकलामानेन कथं कोटिज्यायाः मानं क्रियते, अनयोः योगं कृत्वा कथं त्रिज्यायाः मानं भवति। यदि त्रिज्यामान तुल्यं यदि अनयोः योगः भवति तदा अस्माकं गणितं समीचीनम्। अत्र वस्तुतः 21 विकला न्यूनम् अस्ति, परन्तु अर्धं वा अर्धाधिकं ग्राह्यम् इत्यनेन साम्यं भवति। परन्तु किमर्थम् एतावत् अन्तरमपि आगतम्? यतोहि एक विकलायाः अपि अन्तरम् अत्र न भवेत्। तत्र कारणं किमस्ति? यतोहि अत्र अस्माभिः स्वीकृतः 40 विकला, अत्र 20 विकला, अनयोः त्यागः अत्र अस्माभिः कृतः। अनेनैव एतस्य स्थाने यदि 40 यदि त्याज्य क्रियते तदा एतस्य स्थाने किं क्रियते? 4068 इत्यस्य स्थाने 4069 भवेत्। यतोहि 30 अधिकम् अस्ति, अत्र 20 30 न्यूनम् अस्ति, अतः एतस्य अपि त्यागः। तदा यथा त्रिज्यामानं भवति तद्वत् एव एतस्य मानं भवितुमर्हति। अनेनैव प्रकारेण भुजज्यायाः कोटिज्यायाः मानम् अस्माभिः प्राप्यते। यदि भुजज्यायाः कोटिज्यायाः मानं कथं भवेत् तस्य ज्ञानं न भवति तदा अग्रे गन्तुं न शक्नुमः मित्राणि। यथा उदाहरणम् अद्य मया उपस्थापितम्, एतस्य फोटो स्वीकृत्य अद्य एव प्रेषयामि, परन्तु एतस्य आधारेण अग्रे मया या प्रक्रिया उक्ता तस्य गणितप्रक्रियां कृत्वा प्रेषयतु। मम पर्सनल नंबर मध्ये प्रेषयतु। यदि कुत्रचित् त्रुटिः स्यात् तदा परिमार्जयामि। सुधीश महोदय, भवान् अधुना अस्मिन् क्रमे किञ्चित् सुस्त जायते, लेजी गत ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांतिः शांतिः शांतिः। सर्वेभ्यो नमो नमः। शुभ मिलामः। रिकॉर्डिंग बंद करिए।